द्वादशस्कन्धः अथ नवमोऽध्यायः फ्रॉम श्लोक 21। प्रागुत्तरस्यां शाखायां तस्यापि ददृशे शिशुम् शयानं पर्णपुटके ग्रसन्तं प्रभया तमः महामरकतश्यामं श्रीमद्वदन पंकजम् कम्बुग्रीवं महोरस्कं सुनासं सुन्दरभ्रुवम् महामरकतश्यामं श्रीमद्वदन पंकजम् कम्बुग्रीवं महोरस्कं सुनासं सुन्दरभ्रुवम् पासैजदलकाभातं कम्बुश्रीकर्णताडिमम् विद्रुमाधरभासे शोणायितसुधास्मितम् पद्मगर्भारुणाभाङ्गम् हृद्यहासावलोकनम् श्वासेजद्बलि संविघ्न निम्ननाभिदलोदरम् चार्वङ्गुलिभ्यां पाणिभ्याम् उन्नीय चरणाम्बुजम् मुखे निधाय विप्रेन्द्रः धयन्तं वीक्ष्य विस्मितः तद्दर्शनाद्वीतपरिश्रमो मुदा
परिश्रमो मुदा प्रोत्फुल्लहृत्पद्मविलोचनाम्बुजः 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 प्रहृष्टरोमाद्भुतभावशङ्कितः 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 प्रष्टुं पुरस्तं प्रससार बालकम् प्रष्टुं पुरस्तं प्रससार बालकम् प्रष्टुं पुरस्तं प्रससार बालकम् तद्दर्शनात् प्रीतपरिश्रमो मुदा प्रोत्फुल्लहृत्पद्मविलोचनाम्बुजः प्रहृष्टरोमाद्भुतभावशङ्कितः प्रष्टुं पुरस्तं प्रससार बालकम् तावच्छिशोर्वैश्वसितेन भार्गवः तावच्छिशोर्वैश्वसितेन भार्गवः तावच्छिशोर्वैश्वसितेन भार्गवः तोऽन्तः शरीरं मशको यथा विशत् शरीरं मशको यथा विशते शरीरं मशको यथा विशते तत्राप्यदोन्यस्तमचष्टकृत्स्नशः यथा पुरा ह्यदतीव विस्मितः तावच्छिशोर्वैश्वसितेन भार्गवः शरीरं मशको यथा विशते तत्राप्यदोन्यस्तमचष्टकृत्स्नशः यथा पुरा मुह्यतीव विस्मितः तं रोदसी भगनानन्द्रिसागरान् अद्रिसागरान् द्वीपान् सवर्षान् ककुभः सुरासुरान् वनानि देशान् सरितः पुराकरान् हेटान् व्रजान् आश्रमवर्णवृत्तयः महान्ति भूतान्यत भौतिकान्यसो कालं च नानायुगकल्पकल्पनम् यत्किञ्चिदन्यद्व्यवहारकारणम् ददर्श विश्वं सदिवावभासितम् महाधिभूतान्यभौतिकान्यसो कालं
हिमालयं पुष्पवहां च तां नदीम् हिमालयं पुष्पवहां च तां नदीम् हिमालयं पुष्पवहां च तां नदीम् निजाश्रमं तत्र ऋषीन् अपश्यत् निजाश्रमं तत्र ऋषीन् अपश्यत् निजाश्रमं तत्र ऋषीन् अपश्यत् विश्वं विपश्यन् श्वसितान् चिचोर्वै विश्वं विपश्यन् श्वसितान् चिचोर्वै विश्वं विपश्यन् श्वसितान् चिचोर्वै बहिर्निरस्तोऽन्यपतल्लयाब्धौ बहिर्निरस्तोऽन्यपतल्लयाद्धो बहिर्निरस्तोऽन्यपतल्लयाद्धो हिमालयं पुष्पवहां च तां नदीम् निजाश्रमं तत्र ऋषीन् अपश्यत् विश्वं विपश्यन् श्वसितान् चिचोर्वै बहिर्निरस्तोऽन्यपतल्लयाद्धो तस्मिन् पृथिव्या ककुदिप्ररूढम् तस्मिन् पृथिव्या ककुदिप्ररूढम् तस्मिन् पृथिव्या ककुदिप्ररूढम् पटन् च तत्पर्णपुटे शयानम् पटं च तत्पर्णपुटे शयानम् पटं च तत्पर्णपुटे शयानम् तोकं च तत्प्रेम सुधास्मितेन तोकं च तत्प्रेम सुधास्मितेन तोकं च तत्प्रेम सुधास्मितेन निरीक्षितः अपाङ्गनिरीक्षणेन निरीक्षितः अपाङ्गनिरीक्षणेन निरीक्षितः अपाङ्गनिरीक्षणेन तस्मिन् पृथिव्या ककुदिप्ररूढम् वनं च तत्पर्णपुटे शयानम् तोकं च तत्प्रेम सुधास्मितेन निरीक्षितः अपाङ्गनिरीक्षणेन अथ तं बालकं वीक्ष्य नेत्राभ्यां धिष्ठितं हृदि तं बालकं वीक्ष्य नेत्राभ्यां धिष्ठितं हृदि तं बालकं वीक्ष्य नेत्राभ्यां धिष्ठितं हृदि अभ्ययाद् अतिसङ्क्लिष्टः परिष्वक्तुमधोक्षजम् अभ्ययादतिसङ्क्लिष्टः परिष्वक्तुमधोक्षजम् अभ्ययादतिसङ्क्लिष्टः परिष्वक्तुमधोक्षजम् अथ तं बालकं वीक्ष्य नेत्राभ्यां धिष्ठितं हृदि अभ्ययादतिसङ्क्लिष्टः परिष्वक्तुमधोक्षजम् तावत् स भगवान् साक्षात् योगाधीशो गुहाशयः तावत् स भगवान् साक्षात् योगाधीशो गुहाशयः तावत् स भगवान् साक्षात् योगाधीशो गुहाशयः अन्तर्धदर्शे सद्यः यतेहानीशदैविता अन्तर्धदर्शे सद्यः यतेहानीशदैविता अन्तर्धदर्शे सद्यः यतेहानीशदैविता तावत् स भगवान् साक्षात् योगाधीशो गुहाशयः अन्तर्धदर्शे सद्यः यतेहानीशनिर्मिता समन्वतवटो ब्रह्मन् सलिलं लोकसम्प्लवः समन्वतो ब्रह्मन् सलिलं लोकसम्प्लवः समन्वतो ब्रह्मन् सलिलं लोकसम्प्लवः निरोधाय क्षणादस्य स्वाश्रमे पूर्ववत् स्थितः निरोधाय स्वाश्रमे पूर्ववत् स्थितः
ब्रह्मण्सरियं लोकसम्भवः तिरोधारीश्वरादस्य स्वाश्रमे पूर्ववस्थितः इति श्रीमद्भागवते श्रीमद्भागवते पुराणे पारमहंस्यासंहितायां द्वादशस्कन्धे महाराजदर्शनं नाम नवमोऽध्यायः श्रीहरये नमः श्रीहरे नमः श्रीहरे